नमस्कार मित्राणि शुभसन्ध्या। अद्य भवतां सर्वेषां पुनरेकवारं मोक् टेस्ट् मध्ये सुस्वागतम्। अद्य वयं पुनः संस्कृतशिक्षणसन्दर्भात् केचन प्रश्नाः, पुनश्च संस्कृतसाहित्यसन्दर्भात् केचन प्रश्नाः, संस्कृतव्याकरणसन्दर्भात् केचन प्रश्नानाम् अत्र चर्चां कुर्मः, जानीमः अपि, स्वस्य मूल्याङ्कनमपि कुर्मः। तर्हि इदानीं प्रारम्भं कुर्मः अद्यतनसत्रम्। इतः पूर्वं वयम् इतोपि मोक् टेस्ट् त्रयं कृतवन्तः। यदि तत्र कस्यचित् संशयः अस्ति अथवा तद् वीडियो न दृष्टवन्तः तर्हि उपरि ऐ बटन् मध्ये लिङ्क् अस्ति, तत्र गत्वा भवन्तः द्रष्टुम् अर्हन्ति। अन्यथा मोक् टेस्ट् इत्यादीनाम् अहं स्वतन्त्र प्लेलिस्ट् अपि कृतवान्, तदपि डिस्क्रिप्षन् मध्ये उपलब्धः अस्ति, तत्रापि गत्वा भवन्तः द्रष्टुम् अर्हन्ति। इदानीं वयं प्रारम्भं कुर्मः अद्यतन अभ्याससत्रम्। अत्र प्रथमः प्रश्नः अस्ति, अधोलिखितेषु पञ्चतन्त्रस्य अंशः न वर्तते। पञ्चतन्त्रं वयं जानीमः, अत्र पञ्चतन्त्राणामेव अत्र समागतः सन्ति, अर्थात् पञ्च अध्यायानाम् अत्र समागतः अस्ति। ते भवन्ति मित्रभेदः, मित्रप्राप्तिः, अनन्तरं काकलुकीयः, अपरिखितकारक, लब्धप्रसारणः। एते पञ्च एव भवन्ति पञ्चतन्त्रस्य अंशः। अत्र प्रश्नः अस्ति, अधोलिखितेषु पञ्चतन्त्रस्य अंशः न वर्तते। विकल्पाः सन्ति मित्रभेदः, पुनश्च मित्रप्राप्ति, विद्याप्राप्ति, अन्ते अस्ति लब्धप्रसारणः इति। अतः पूर्वमेव अहम् उक्तवान् पञ्चतन्त्रस्य पञ्च अंशाः सन्ति, अतः भवन्तः अपि एतस्य उत्तरं जानन्ति। अत्र समुचितविकल्पः भवति विद्याप्राप्ति इति। विद्याप्राप्तिविषये अत्र उल्लिखितः नास्ति। पञ्चतन्त्रविषये अस्ति, अतः पञ्चतन्त्रस्य रचयिता भवन्ति पण्डितविष्णुशर्मा। बालानां सुखाय सह पशुपक्षिणां चरित्रम् आधारीकृत्य एव पञ्चतन्त्रग्रन्थस्य रचनां करोति। अस्तु, अग्रे गच्छामः। अनन्तरमस्ति, नक्तं दधि न खाद, अव्ययपदं चिन्वतु। नक्तं दधि न खाद, अत्र अव्ययपदं किम् अस्ति एकवारं चिन्वतु। नक्तं न, नक्तं पुनश्च न अथवा किमपि न। अत्र नक्तम् अर्थात् भवति रात्रिकालस्य इति बोधनं भवति। नक्तम् इति पदम् अपि अव्ययपदं भवति। अतः यथा रात्रिकाले तत्र सप्तमीविभक्ति भवति, तथैव नक्तम् इति शब्दस्य सप्तमीविभक्ति न भविष्यति, यतोहि नक्तम् इति पदः अव्ययपदः भवति। एकः अव्ययपदः नक्तम् अस्ति, अपरम् एकम् अव्ययपदः न अस्ति। अतः अत्र समुचितविकल्पः भवति तृतीय ऑप्शन एव, नक्तं न। अग्रे गच्छामः। शुद्धवाक्यं चिन्वतु। अत्र शुद्धवाक्यं किम् अस्ति तदेव चेतव्यम् अस्ति। नास्ति पापं मिथ्ययाः परम्। अग्रे अस्ति पुनः, प्रातः भ्रमणं करणीयं, वृथा चिन्तनं मास्तु। अत्र प्रश्ने एव सामान्य अशुद्धता अस्ति, अशुद्धवाक्यं चिन्वतु इति। नास्ति पापं मिथ्ययाः परं प्रथमं वाक्यं। द्वितीयमस्ति प्रातः भ्रमणं करणीयम्। अग्रिमं वाक्यमस्ति वृथा चिन्तनं मास्तु। अग्रे अस्ति सर्वदा सुखी भव। ये जानन्ति सम्यक् उत्तरम् अत्र वक्तुम् अर्हन्ति। अत्यन्तं सरलः प्रश्नः एव अस्ति, सामान्यप्रश्ने एव अत्र अशुद्धता एव आसीत्। ये उत्तरं जानन्ति कामेण्ट् बाक्स् मध्ये अपि लिखन्तु। नास्ति पापं मिथ्ययाः परम् अथवा प्रातः भ्रमणं करणीयं, वृथा चिन्तनं मास्तु, सर्वदा सुखी भव। उत्तरं ये जानन्ति लिखन्तु। अत्र सम्यक् उत्तरं भवति प्रथम विकल्पः, नास्ति पापं मिथ्ययाः परं। यतोहि मिथ्या शब्दः किम् अस्ति, अव्ययपदः अस्ति। अतः अव्ययपदानां विभक्तिनिरूपणं न भवति। अतः नास्ति पापं मिथ्या परम् इति भवति केवलम्। अग्रिमप्रश्नः अस्ति चतुर्थप्रश्नः, शुद्धवाक्यं चिन्वतु। कृषकाणाम् अभावः पूरणीयः। पुनः अस्ति, हेलायाः परिणामः भयङ्करः, मर्कटेन फलानि खादितानि, मित्राणां विवादः न सुखावः। अयं प्रश्नः णत्वविधिसन्दर्भात् एव अस्ति, अतः किञ्चित् ध्यानेन स वयं पश्यामः। कृषकाणाम् इति अत्र कृषकाणां न भवति, कृषकाणां भवति। रुरश मूर्धन्यस्य आगच्छति चेत् तत्र नस्य णकारः भवति। पुनश्च पूरणीयः र अस्ति, अतः अत्र पूरणीय भवति। पूरणीय इति अशुद्धम् अस्ति, अतः प्रथमविकल्पः न भवति। अग्रिमे अस्ति हेलायाः परिणामः इति नास्ति, परिणामः।
हेळयः परिणामः भयङ्करः। पुनः अस्ति मर्कटेन फलानि खादितानि। मर्कटेन इति भवति, मर्कटेन इति नास्ति। पुनश्च मित्राणां विवादः न सुखावहः। अतः अत्र सम्यक् उत्तरं भवति अन्तिमविकल्पः एव, मित्राणां विवादः न सुखावहः इति। यतोहि अत्र मित्राणाम् इति शब्दस्य णकारस्य एव नकारस्य ण इति भवति। अग्रिमं विकल्पं गच्छामः। अग्रिमः प्रश्नः अस्ति शुद्धं वाक्यं चिनोतु। अत्र प्रश्नः सत्त्वमितिसन्दर्भात् एव अस्ति। परिवेशस्य परिष्कारः कर्तव्यः। द्वितीयं वाक्यं भवति ऋषिषु वाल्मीकि श्रेष्ठः। धनुष्टङ्कार एकः विषमः रोगः। पुनः अस्ति वृद्धः विषण्णः सञ्जातः। सत्त्वमितिसन्दर्भात् अस्ति, अतः भवन्तः स्वयमपि चिन्तयन्तु कुत्र कुत्र परिवर्तनीयः। अत्र पश्यन्तु परिष्कारः, परिष्कारः किं भवति, अत्र मूर्धन्यस्य एव आगमिष्यति अत्र। पुनश्च अग्रे अस्ति ऋषिषु, अत्रापि संशयः अस्ति, अत्रापि किं परिवर्तनं भविष्यति। धनुष्टङ्कार एकः विषमः रोगः, इदं वाक्यं सम्यक् अस्ति। पुनः अस्ति वृद्धः विषण्णः सञ्जातः। विषण्णः अत्र अशुद्धम् अस्ति। अत्र सर्वत्र यत्र यत्र अहं दर्शितवान्, पायिण्ट् कृतवान्, तत्र किं भवति, मूर्धन्यस्य एव आगमिष्यति। अतः अत्र सम्यक् वाक्यं भवति धनुष्टङ्कार एकः विषमः रोगः इति। अग्रिमं प्रश्नं प्रति गच्छामः। अनुवादमुख्यतः कतिविधः? अनुवादमुख्यतः कतिविधः इति अत्र प्रश्नः अस्ति। चत्वारः विकल्पाः सन्ति, 2, 3, 4, 7। बहुजनाः 4 इति लिखन्ति, किन्तु अत्र सम्यक् उत्तरं किम् इति एकवारम् अहं स्पष्टतां करोमि। अत्र अनुवाद इति सन्दर्भात् प्रश्नः अस्ति, न तु अनुवादविधिसन्दर्भात्। अनुवादविधि अथवा अनुवादविधिद्वारा यत् पाठनमस्ति सा विधि, पुनश्च अनुवादमध्ये प्रभेदः अस्ति। अनुवादनं केवलम् अनुवादशिक्षणं भवति, अनुवादविधि पाठनस्य विधिः एव भवति। अतः अत्र सम्यक् उत्तरं भवति 2 इति। अनुवादः मुख्यतः द्विविधः भवति। एकं वर्तते आक्षरिक अनुवाद। आक्षरिक अनुवाद इति प्रथमं भवति। द्वितीयं भवति अनुकृति इति। एतत्तु प्रथमम् अस्ति, द्वितीयं भवति अनुकृति इति। आक्षरिक, द्वितीयं भवति अनुकृति इति। अतः अनुवादः मुख्यतः द्विविधः भवति। किन्तु व्याकरणशिक्षा अनुवादपद्धतीनां विषये यदा चर्चां कुर्मः, तत्र अनुवादः कतिविधः, तत्र भिन्नं भवति। तत्र भाषानुवादः, छायानुवादः, अक्षरानुवादः, एवं प्रकारेण तत्र चतुर्विधाः भवन्ति। किन्तु अत्र अनुवाद इत्युक्ते कतिविधः, अनुवादशिक्षणसन्दर्भे अस्ति, अतः अनुवादः द्विविधः एव भवति। अग्रिमं प्रश्नं प्रति गच्छामः। अत्यन्तं महत्त्वपूर्णप्रश्नं भवति। प्रायः छात्राः अत्र अशुद्धतामपि कुर्वन्ति। संस्कृतभाषायाम् आदिवाङ्मयः भवति। अत्यन्तं सरलः प्रश्नः। अत्र अधिकम् अहं चर्चां कर्तुमपि न इच्छामि। रामायणं 4 विकल्पाः सन्ति एव। रामायणं, पुनश्च अष्टाध्यायी, पाणिनि अष्टाध्यायी अस्ति, ऋग्वेद, यजुर्वेद। सामान्यरूपेण वयं तु उत्तरम् अत्र जानीमः एव। ऋग्वेदे अस्माकं किं भवति, आदिवाङ्मयः एव भवति। रामायणविषये अस्ति, अतः रामायणविषये वदामि। प्रथमं आदिकाव्यमेव भवति रामायणं। रामायणस्य रचयिता वाल्मीकि भवति। अष्टाध्यायी भवति, प्रथमव्याकरणग्रन्थः इति वक्तुं शक्नुमः। एतस्य रचयिता भवन्ति महर्षि पाणिनि। यजुर्वेदः भवति प्रथमगद्यसाहित्यं भवति। अतः एवं प्रकारेण सर्वेषां विषये अपि सामान्यचर्चामपि वयं कुर्मः। रामायणम् आदिकाव्यम्, अष्टाध्यायी प्रथमव्याकरणग्रन्थः भवति, यस्य रचयिता पाणिनि। रामायणस्य रचयिता वाल्मीकि। पुनश्च यजुर्वेद प्रथमः गद्यसाहित्यं भवति। अग्रिमं प्रश्नं प्रति गच्छामः। कः वाक्यपद्यकारः? एतदपि अत्यन्तं सरलः प्रश्नः अस्ति, किन्तु विकल्पान् वयम् एकवारं पश्यामः। बाणभट्टः, भट्टोचिदीक्षितः, भर्तृहरिः, पाणिनि। वाक्यपद्य इति ग्रन्थस्य रचयिता भवन्ति, व्याकरणसम्बन्धीयग्रन्थः वर्तते वाक्यपद्यम्। एतस्य रचनाकारः भवन्ति भर्तृहरिः एव। बाणभट्टस्य प्रसिद्धं भवति कादम्बरी। पुनश्च पाणिनि प्रसिद्धं भवति अष्टाध्यायी। भर्तृहरेः शतकत्रयं, यत्र नीतिशतकम् अस्ति, पुनश्च शृङ्गारशतकं,
पुनश्च वैराग्यशतकम् एवं प्रकारेण शतकत्रयं प्रसिद्धं वर्तते। पुनश्च तस्य संस्कृतव्याकरणक्षेत्रे अपि अमूल्ययोगदानमस्ति। तस्य रचना भवति, कृतिः भवति वाक्यपद्य इति ग्रन्थः भवति। वाक्यपद्यविषये तु व्याकरण ये वैयाकरणीयाः सन्ति ते तु जानन्ति एव। वयं तत्र सामान्यरूपेण चर्चां कुर्मः। अद्य सायं 3 अपि अपराह्न 3 भर्तृहरिसम्बन्धे तस्य कृतीनां सन्दर्भे स्वतन्त्र वीडियो अहं निर्मामि, तदपि भवन्तः तत्र द्रष्टुम् अर्हन्ति। अग्रिमः प्रश्नः अस्ति, निम्नोक्तेषु भाषापरिवारस्य शतं वर्गे नास्ति। अधोभागे ये भाषाः सन्ति तासु का भाषा भाषापरिवारस्य शतं वर्गे मध्ये नास्ति। ईरानी भाषा, आधुनिकी फार्सी, इंग्राजी भाषा किमपि न। अत्यंत कश्चन महत्वपूर्णभागः भवति। एतस्मात् सन्दर्भात् एकः अङ्कः निश्चयेन समागन्तुम् अर्हति। अतः भवन्तः एतद् भागम् अवश्यं पश्यन्तु। एतस्य तु वीडियो अपि नास्ति, अहम् एतस्य वीडियो निर्माय अपि प्लेलिस्ट् मध्ये अपि संस्थापयिष्यामि। अस्तु, इदानीम् एतस्य उत्तरं ये जानन्ति कामेण्ट् बाक्स् मध्ये लिखन्तु। निम्नोक्तेषु भाषापरिवारस्य शतं वर्गे नास्ति। ईरानी भाषा भाषापरिवारस्य शतं वर्गे अस्ति, आधुनिकी फार्सी अपि अस्ति, किन्तु इंग्रजी भाषा भाषापरिवारस्य शतं वर्गे मध्ये नास्ति। अतः किमपि न भवति। अतः सम्यक् उत्तरं भवति इंग्रजी भाषा इति। अग्रिमं प्रश्नं प्रति गच्छामः। संस्कृतभाषायाः मातृशब्दः जर्मनी भाषायां डेस् भवति। अर्थात् भाषायाम् इति भवति, भाषायाः इति अभवत्। जर्मनी भाषायां किं भवति, अनुवादेन किं भवति? मोदर्, पुनश्च मुटर्, अग्रे अस्ति मोटर्, पुनश्च अस्ति माटा इति। सम्यक् उत्तरं ये जानन्ति बाक्स् मध्ये लिखन्तु एव, कामेण्ट् बाक्स् मध्ये। अत्र सम्यक् उत्तरं भवति मुट्टरि इति, MUTTER। एतदपि कश्चन अत्यन्तं महत्त्वपूर्णभागः अस्ति। बहुवारम् एतस्मात् सन्दर्भात् प्रश्नः आगच्छति एव। अतः एतदपि किञ्चित् वयं स्मरणे स्थापयामः। अग्रिमं प्रश्नं प्रति गच्छामः। निम्नोक्तेषु का भाषा आर्यभाषा अन्तर्भुक्ता न? भारतीय आर्यभाषा या अस्ति, भारतीयभाषा विभक्तद्वयं भवति, द्राविडभाषा पुनः आर्यभाषा। आर्यभाषायाः अन्तर्भुक्ता नास्ति। हिंदी, अहमिया, ओडिया, तेलुगु। सम्यक् उत्तरं ये जानन्ति कमेण्ट् बाक्स् मध्ये लिखन्तु एव। हिंदी, अहमिया, ओडिया, तेलुगु इति। अत्र सम्यक् उत्तरं भवति तेलुगु। तेलुगुभाषा आर्यभाषायाः अन्तर्भुक्ता नास्ति। अन्ये हिंदी, अहमिया, ओडिया, वंगाली एते भाषाः आर्यभाषायाः अन्तर्भुक्ता भवन्ति, किन्तु तेलुगु, तमिळ्, मलयालम् एताः भाषाः द्राविडभाषायाः अन्तर्भुक्ता भवन्ति। भाषासम्बन्धी अपि परिवारवर्गः यदस्ति तस्य सम्बन्धे अपि एकं स्वतन्त्र वीडियो अपि शीघ्रम् अहं निर्मामि। कालिदासस्य कः काव्यग्रन्थः भारतस्य भौगोलिकसीमां दर्शयति? वयं जानीमः एव, कविकुलगुरुकालिदासः तस्य 7 कृतयः सन्ति, यत्र महाकाव्यद्वयं, खण्डकाव्यं द्वयं, रूपकत्रयम्, अर्थात् आहत्य 7 कृतयः एव प्रसिद्धाः सन्ति। तेषु एका का कृतिः अस्ति या भारतस्य भौगोलिकसीमां दर्शयति? अत्र विकल्पाः सन्ति। सर्वे विकल्पाः एव, सर्वत्र एव 4 विकल्पाः एव कालिदासस्य एव सन्ति। ऋतुसंहारः, कुमारसम्भवः, रघुवंशं, मेघदूतं। वक्तुम् अर्हन्ति भवन्तः। अत्र ऋतुसंहारः पुनश्च मेघदूतः भवति खण्डकाव्यः, कुमारसम्भवः, रघुवंशः भवन्ति महाकाव्यः। सम्यक् उत्तरम् अत्र भवति कुमारसम्भवः इति। कुमारसम्भवः काव्यग्रन्थे कालिदासः भारतस्य भौगोलिकस्थितिं दर्शयति। कुमारसम्भवविषये कुमारसम्भवे किं वर्णितः अस्ति? कुमारस्य जन्म अर्थात् कार्तिकेयस्य जन्मविषये अत्र वर्णितः अस्ति। गतदिने एव कालिदासस्य रचना पुनश्च तस्य जीवनचरित्रविषये स्वतन्त्र वीडियो अपि कृतवान्। यदि भवन्तः न दृष्टवन्तः, उपरि ऐ बटन् मध्ये अस्ति, तद् द्रष्टुम् अर्हन्ति। तत्र सम्यक् विकल्पः भवति कुमारसम्भवः इति। अग्रिमं विकल्पं प्रति गच्छामः, प्रश्नं प्रति। श्रीजगन्नाथविश्वविद्यालयः कदा निर्मितः? वयं जानीमः एव, उत्कलप्रदेशे एकः एव संस्कृतविश्वविद्यालयः अस्ति, तद् भवति श्रीजगन्नाथसंस्कृतविश्वविद्यालयः। तर्हि श्रीजगन्नाथसंस्कृतविश्वविद्यालयः कदा निर्मितः इति प्रश्नः अस्ति। अत्र विकल्पाः सन्ति 1983, 1981, पुनश्च 1982, पुनश्च 1985 इति।
ये सम्यक् उत्तरं जानन्ति अथवा तत्रस्थे छात्राः सन्ति ते तु निश्चयेन अत्र उत्तरं लेखितुम् अर्हन्ति। अत्र समुचितविकल्पः भवति 1981। 1981 तमवर्षे एव अत्र पूरीजिल्लायां श्रीजगन्नाथविश्वविद्यालयस्य निर्माणम् अभवत्। एतस्य उद्घाटनमपि तदानीन्तन यः मुख्यमन्त्री आसीत् सः एव कृतवान्। प्रायः यावत् मम स्मरणे आगच्छति तद्दिनमपि हेरापञ्चमी इति आसीत्। तदानीन्तन मुख्यमन्त्री जानकीवल्लभपट्टनायक् महोदय एतस्य अपि उद्घाटनं कृतवान्। पुनश्च अत्रापि 2012 तमवर्षे अर्थात् अत्रापि 20अधिक-12 2012 तमवर्षे किम् अभवत्, अत्रापि शिक्षाशास्त्रविभागस्य अपि प्रारम्भः अभवत्। अस्तु, अग्रे गच्छामः। कदा मार्क्स् मुलर् ऋग्वेदस्य अनुवादं प्रकाशितवान्? वयं जानीमः कश्चन पाश्चात्य एव साहित्यिकः एव मार्क्स् मुलर्। सः कदा ऋग्वेदस्य अनुवादं प्रकाशितवान्? 1857, 1856, 1864, 1865। सम्यक् उत्तरं ये जानन्ति ते कामेण्ट् बाक्स् मध्ये उत्तरमपि दातुम् अर्हन्ति। अत्र सम्यक् उत्तरं भवति मार्क्स् मुलर् 1857 तमे वर्षे एव ऋग्वेदस्य अनुवादं कृतवान्। पुनश्च तस्य अनुवादमपि प्रकाशनमपि कृतवान्। अग्रिमं प्रश्नं प्रति गच्छामः। 1783 तमे वर्षे भारतस्य राजधानी का आसीत्? वयं जानीमः सर्वे इदानीं भारतस्य राजधानी नवदेहली अस्ति, किन्तु 1783 तमे वर्षे भारतस्य राजधानी का आसीत्? पूर्वमपि एषः प्रश्नः 2018 OSCT मध्ये अपि आसीत् एव। ये सम्यक् उत्तरं जानन्ति लिखन्तु एव उत्तरम् अत्र। अत्र सम्यक् उत्तरं भवति कोल्काता। 1783 तमे वर्षे भारतस्य राजधानी तथा आसीत् कोल्काता एव आसीत्। यतोहि कोल्काता मध्ये यत् बन्दरम् अस्ति अर्थात् सामुद्रिकस्थानम् अस्ति, तेन मार्गेण एव आङ्ग्लजनाः भारतं प्रति गमनागमनं कुर्वन्तः आसन्। अतः तत् स्थानमेव ते किं कृतवन्तः, 1783 तमे वर्षे कोल्काताम् एव राजधानीरूपेण स्थापितवन्तः। पुनश्च एतस्मिन् सन्दर्भे अर्थात् 1783 तमे वर्षे किमर्थमपि राजधानी अभवत्, सः अपि कश्चन अन्यविषयः अस्ति। अग्रिमः प्रश्नः अस्ति, अष्टाध्यायी रचयिता महर्षि पाणिनिं भाषावैज्ञानिकाः किं वदन्ति? ये भाषावैज्ञानिकाः सन्ति ते महर्षि पाणिनिं किम् इति वदन्ति? किं वदन्ति? फादर ऑफ संस्कृत, फादर ऑफ ग्रामर, गॉड ऑफ संस्कृत, गॉड ऑफ ग्रामर। सम्यक् उत्तरं ये जानन्ति अत्र लिखितुम् अर्हन्ति। अत्र सम्यक् उत्तरं किं भवति? ये भाषावैज्ञानिकाः सन्ति ते किं वदन्ति? पाणिनि महर्षि पाणिनिम् अष्टाध्यायी रचयिता महर्षि पाणिनिं किं वदन्ति? ते व्याकरणजनकः इति वदन्ति। व्याकरणजनकः अर्थात् फादर ऑफ ग्रामर इति ते महर्षि पाणिनिं वदन्ति। अर्थात् अष्टाध्यायी रचयिता महर्षि पाणिनेः रचनाः बहु सम्यक् आसीत्, यस्मात् कारणात् तं ये इदानीन्तन भाषावैज्ञानिकाः ते अपि फादर ऑफ ग्रामर इति वदन्ति। स्वरव्यञ्जनवर्णस्य उच्चारणस्थानानुसारं तेषां स्थापनम् इत्यादि सर्वमेव तत्र अत्यन्तं महत्त्वपूर्णं वर्तते। चर्चां न करोमि अत्र अष्टाध्यायीविषये। अग्रिमं प्रश्नं प्रति गच्छामः। कस्य अनुवादः चार्ल्स् विल्किन्स् कृतवान्? कश्चन पाश्चात्य साहित्यिकः एव चार्ल्स् विल्किन्स्। सः कस्य अनुवादं कृतवान्? अष्टाध्यायीग्रन्थस्य, श्रीमद्भगवद्गीता, पुनः कथासरिताः, पुनश्च ऋग्वेदः। अत्र 4 विकल्पाः सन्ति। ये सम्यक् उत्तरं जानन्ति ते कामेण्ट् बाक्स् मध्ये लिखन्तु एव। कस्य अनुवादं चार्ल्स् विल्किन्स् कृतवान्? अत्र सम्यक् उत्तरं भवति श्रीमद्भगवद्गीतायाः अनुवादः चार्ल्स् विल्सन् महोदयः एव प्रारम्भिकसमये करोति। विल्किन्स् इति न, विल्सन् इति भवति। श्रीमद्भगवद्गीतायाः साकं पुनश्च सः हितोपदेशस्य अपि अनुवादं कृतवान् आङ्ग्लभाषया। तदा कालः आसीत् 1785 तमवर्षे एव चार्ल्स् विल्सन् महोदयः श्रीमद्भगवद्गीता पुनश्च हितोपदेश पुस्तकद्वयस्य एव आङ्ग्लभाषया अनुवादं करोति। कदाचित् एवमपि प्रश्नः भवितुम् अर्हति, कदा कृतवान् अथवा कः कृतवान् इति अपि भवितुम् अर्हति। प्राथमिकस्तरे छात्रान् पञ्चतन्त्रं हितोपदेशपाठनस्य किम् उद्देश्यम् अस्ति? प्राथमिकस्तरार्थात् ये लघुबालाः सन्ति तेषां कृते यदा वयं पञ्चतन्त्रं पाठयामः अथवा हितोपदेशं पाठयामः, तत् पाठनस्य किं लक्ष्यम् अस्ति इति प्रश्नः अस्ति।
किमर्थं वयं पाठयामः, अस्माकम् उद्देश्यं किम् अस्ति, लक्ष्यं किम् अस्ति। ज्ञानात्मकम् तेषां ज्ञानक्षेत्रे वृद्धिः भवतु, अतः तेषां ज्ञानवर्धनाय पाठयामः। पुनश्च चिन्तनशक्तेः वृद्धिः भवतु, भावनाशक्तेः बुद्धिः भवतु, अतः पाठयामः। अथवा कौशलात्मक अर्थात् से विभिन्नेषु कार्यक्षेत्रेषु कुशलाः भवन्तु, तेषां चिन्तने परिवर्तनं भवतु, कौशलज्ञानाय पाठयामः। सम्यक् उत्तरं ये जानन्ति वक्तुम् अर्हन्ति अथवा किमपि न। अत्र सम्यक् उत्तरं भवति ज्ञानात्मकाय एव वयं पाठयामः। प्राथमिकस्तरे ये छात्राः सन्ति तान् वयं पञ्चतन्त्रं पुनश्च हितोपदेशं किमर्थं पाठयामः, तेषां ज्ञानात्मक ज्ञानं वृद्धिः भवतु, अस्माकं लक्ष्यं भवति ते समाजे कथं स्थातव्यम् इत्यादि विषये अपि जानन्तु, तदेव अस्माकं लक्ष्यं भवति। शिक्षणप्रणाली कतिधा भवति, अग्रिमः प्रश्नः अस्ति, शिक्षणप्रणाली कतिधा भवति। अत्र चतुर्विधा, पुनश्च त्रिविधा, द्विविधा, पुनश्च पञ्चविधा। सम्यक् उत्तरं ये जानन्ति ते वक्तुम् अर्हन्ति। शिक्षणप्रणाली सन्दर्भे प्रश्नः अस्ति, शिक्षणसोपानानां विषये नास्ति, भाषापाठनस्य सोपानानां विषये नास्ति। भाषापाठनाय कति सोपानानि सन्ति इति पृच्छति चेत् 4 इति वक्तुम् अर्हामः, किन्तु अत्र शिक्षणप्रणाली सन्दर्भे अस्ति। शिक्षणप्रणाली कतिधा भवति इति प्रश्नः अस्ति। अस्माकं शिक्षणप्रणाली भवति द्विधा। ते च के, ते भवन्ति लिखित पुनश्च मौखिक। यदस्माकं ग्रहण पुनश्च अभिव्यक्ति अस्ति तदेव अस्ति। शिक्षणं द्विधा भवति, एकं भवति लिखनप्रणाली, यत्र वयं लिखामः तदेव भवति लिखनप्रणाली, पुनश्च अस्ति मौखिक। मौखिकमध्ये के आगच्छन्ति, मौखिकमध्ये आगच्छन्ति भाषणकौशलं, श्रवणकौशलं, लिखनमध्ये पठनलेखनकौशलम् एव आगच्छन्ति। अग्रिमं प्रति गच्छामः। शान्तचित्तश्रवणं कस्य श्रवणस्य अन्तर्भुक्तः भवति। जानीमः वयं श्रवणविषये, श्रवणं द्विविधं भवति, एकमस्ति सामान्यश्रवणं, पुनश्च अस्ति चयनात्मकश्रवणं। तत्र शान्तचित्तश्रवणं कस्य श्रवणस्य अन्तर्भुक्तः भवति। सामान्यश्रवणं, पुनश्च चयनात्मकश्रवणं, पर्याप्तश्रवणम्, एकाग्रश्रवणं। श्रवणसन्दर्भे ये सम्यक् रूपेण अधीतवन्तः ते एतस्य उत्तरं वक्तुम् अर्हन्ति। ये उत्तरं जानन्ति कमेण्ट् बाक्स् मध्ये उत्तरं लिखन्तु। शान्तचित्तश्रवणम् अर्थात् चित्तं शान्तं कृत्वा यदि वयं शृणुमः तर्हि तद् कस्य श्रवणस्य अन्तर्भुक्तः भवति, सामान्य अथवा चयनात्मक, पर्याप्त, एकाग्र। अत्र सम्यक् उत्तरं भवति सामान्य श्रवणस्य अन्तर्भुक्तः भवति। पुनरेकवारं वदामि, यत् श्रवणं भवति तद् भवति द्विविधम्। एकमस्ति सामान्यं श्रवणं, द्वितीयमस्ति चयनात्मकश्रवणं। सामान्यश्रवणे के आगच्छन्ति, सामान्यश्रवणे पर्याप्तश्रवणं, बाधाहीनश्रवणं, शान्तचित्तश्रवणम्, एकाग्रश्रवणम्, अनौपचारिकश्रवणं। तथैव चयनात्मकश्रवणे समस्यामूलकश्रवणं, नूतनशब्दः, संरचनात्मकश्रवणं, व्याकरणस्य रूपं, पुनश्च सन्दर्भवाक्यश्रवणम्। एवं प्रकारेण अत्रापि पञ्चविधयः सन्ति। अत्र सम्यक् उत्तरं भवति शान्तचित्तश्रवणं सामान्यश्रवणस्य अन्तर्भुक्तः भवति। चयनात्मकश्रवणस्य अन्तर्भुक्तः नास्ति। एतेषु कः चयनात्मकश्रवणस्य अन्तर्भुक्तः नास्ति एव। अत्र वकारे मध्ये किं रेखायाः नास्ति, रेखा नास्ति, दद्मः वयम् अत्र। पश्यामः, चयनात्मकश्रवणस्य अन्तर्भुक्तः नास्ति समस्यामूलकं, नूतनशब्दः, पुनश्च संरचनात्मकः अथवा अनौपचारिकः। विगतप्रश्ने एव अहं स्पष्टतां कृतवान् श्रवणविषये। सामान्यश्रवणे के सन्ति, पर्याप्त, बाधाहीन, शान्तचित्त, एकाग्र, अनौपचारिक। अत्र अनौपचारिक आगच्छति कुत्र, चयनात्मकश्रवणे। अतः अत्र सम्यक् उत्तरं भवति अनौपचारिकम् इति। तथैव चयनात्मकश्रवणे के भवन्ति, समस्यामूलक, नूतनशब्दः, संरचनात्मकः, पुनश्च व्याकरणरूपः, सन्दर्भवाक्यश्रवणम्, एते सर्वे भवन्ति चयनात्मकश्रवणे। अतः अत्र सम्यक् उत्तरं भवति अनौपचारिकश्रवणं। यतो हि अनौपचारिकश्रवणं कुत्र आगच्छति, सामान्यश्रवणस्य अंशः भवति एव। अग्रिमः प्रश्नः अस्ति, संस्कृत आयोगस्य निर्माणं कदा अभवत्। वयं सर्वे जानीमः, संस्कृतभाषायाः सुरक्षानिमित्तं स्वाधीनभारते प्रथमवारम् एकस्य आयोगस्य अपि निर्माणम् अभवत्। तस्य आयोगस्य अपि तदा प्रमुखः आसीत् सुनीता चटर्जी महोदय। अतः अत्र सम्यक् उत्तरं किं भवति, कदा एतस्य संस्कृत आयोगस्य निर्माणम् अभवत्। अत्र विकल्पाः सन्ति 1856, 1956, 1954 अथवा किमपि न। सम्यक् उत्तरं प्रायतः जानन्ति इति चिन्तयामि। अत्यन्तः सरलः प्रश्नः अस्ति।
प्रथमसंस्कृतायोगस्य निर्माणं भवति 1956 तमवर्षे भवति। एतस्य आयोगस्य तदा मुख्यः भवन्ति सुनीति चटर्जी महोदयः। एतस्य आयोगस्य निवेदनं किम् आसीत्? एतस्य निर्माणं किमर्थम् अभवत्? न पूर्वं यत् आयोगः आसीत् माध्यमिकशिक्षा आयोगः, सः आयोगः एव वदति संस्कृतभाषां माध्यमिकस्तरे पाठनाय। अतः संस्कृतभाषां कथं पाठयामः विद्यालयस्तरे माध्यमिकस्तरे तत्सर्वं सम्पूर्णं किं पाठनीयं, पुनश्च सम्पूर्णपाठ्यक्रमः कथं भवेत् इत्यादि विषये एव संस्कृत आयोगः एव वदति। अतः एतस्य आयोगस्य अर्थात् स्वाधीनभारतस्य प्रथमसंस्कृत आयोगस्य निर्माणं 1956 तमवर्षे भवति। अग्रिमप्रश्नः अस्ति, द्वितीयसंस्कृत आयोगस्य निर्माणं कदा भवति? 1986-87, पुनश्च 2005-06, पुनश्च 2009-10, पुनश्च 2014-15। अत्रापि सम्यक् उत्तरं ये जानन्ति वक्तुम् अर्हन्ति। अत्यन्तं कश्चन महत्त्वपूर्णः प्रश्नः भवति, यतोहि बहुवर्षात् परम् एकस्य संस्कृत आयोगस्य पुनः निर्माणं भवति। अतः एतस्य समुचितः विकल्पः भवति 2014-15। 2014-15 तमवर्षे एव तदानीन्तन काङ्ग्रेस् सर्वकारः संस्कृतभाषायाः सुरक्षानिमित्तं पुनश्च तस्य उन्नतिनिमित्तमेव द्वितीयसंस्कृत आयोगस्य निर्माणं करोति। किन्तु अनन्तरमेव तस्य सर्वकारमपि गच्छति, पुनश्च नूतनसर्वकारः आगच्छति। अस्तु, एतत् द्वितीय संस्कृत आयोगस्य निर्माणं कदा अभवत् इत्युक्ते 2014-15 तमवर्षे एव अभवत्। एतस्य तदा अध्यक्षः कः आसीत्? एतस्य अध्यक्षः आसीत् सत्यव्रत शास्त्री महोदयः इति। सत्यव्रत शास्त्री महोदयः एतस्य अध्यक्षः आसीत्। सत्यव्रत शास्त्री महोदयः केन्द्रीय साहित्य अकाडेमी पुरस्कारं प्राप्तवान्, पुनश्च ज्ञानपीठ, भारतस्य सर्वोच्च साहित्यिक पुरस्कारं ज्ञानपीठ पुरस्कारं, पुनश्च केन्द्र साहित्य अकाडेमी पुरस्कारद्वयमपि प्राप्तवान् सत्यव्रत शास्त्री महोदयः। द्वितीय संस्कृत आयोगस्य अध्यक्षः आसीत् एव। कदा अभवत् इत्युक्ते 2014-15 तमवर्षे अभवत्। अग्रिमप्रश्नः अस्ति, नूतनशिक्षानीत्यानुगुणं संस्कृतपाठनाय STS प्रयोगस्य कः अभिप्रायः अस्ति? तत्र सः सर्वकारः वदति, सर्वकारः अर्थात् तत्र शिक्षामन्त्रालयपक्षतः या नूतनशिक्षानीतिः समागता, तत्र संस्कृतशिक्षणाय अर्थात् संस्कृतं पाठनाय STS नियमस्य प्रयोगाय एव सः वदति। अत्र STS इति शब्दस्य कः अर्थः भवति? सिम्पल् टु संस्कृत, संस्कृत टु सिम्पल्, संस्कृत थ्रो संस्कृत, संस्कृत टु संस्कृत। ये सम्यक् उत्तरं जानन्ति ते वक्तुम् अर्हन्ति एव। अत्यन्तं महत्त्वपूर्णः प्रश्नः अस्ति, संस्कृतशिक्षणसन्दर्भात् एव अस्ति। अत्र समुचितः विकल्पः भवति संस्कृत थ्रो संस्कृत, अर्थात् संस्कृतभाषां संस्कृतेन पाठयतु इति एव सर्वकारस्य आदेशः अस्ति। अत्र नियमः नास्ति, आदेशः अस्ति। संस्कृतभाषां ये पाठयन्ति विद्यालयस्तरे शिक्षकाः, माध्यमिकस्तरे भवतु उच्चमाध्यमिकस्तरे भवतु यत्र कुत्रापि भवतु, तत्र संस्कृतं संस्कृतभाषाद्वारा पाठयन्तु इति तस्य नियमः अस्ति। यस्य शॉर्टकट फॉर्म अस्ति STS, संस्कृत थ्रो संस्कृत इति। अतः ये केपि इदानीं संस्कृतं पाठयितुं समर्थाः न सन्ति अथवा वक्तुं न समर्थाः सन्ति, ते अवश्यं संस्कृतेन पाठयितुम् अथवा वक्तुं प्रयासरताः भवन्तु, येन अग्रे तेषां शिक्षकतायाः परं सुगमं भविष्यति। अग्रिमप्रश्नः पुनश्च नूतनशिक्षानीतितः एव अस्ति। नूतनशिक्षानीत्यानुगुणं संस्कृतपाठनाय SSCS प्रयोगस्य कः अभिप्रायः? अत्र S इति सब्जेक्ट् मध्ये अस्ति एव सामान्यरूपेण। SSC इति कथनस्य कः अभिप्रायः? स्टाफ सिलेक्शन कमीशन संस्कृत, सिंपल स्टैंडर्ड संस्कृत, पुनश्च अस्ति सिंपल सेक्शन सिलेक्शन संस्कृत अथवा संस्कृत सिलेक्शन कमिश्नर। सम्यक् उत्तरं ये जानन्ति वक्तुम् अर्हन्ति। SSC इति कथनस्य कः अभिप्रायः? अत्र सम्यक् उत्तरं भवति सिंपल स्टैंडर्ड संस्कृत, अर्थात् छात्राणां कृते यदि वयं संस्कृतं पाठयामः, अस्माकं भाषा कीदृशी भवेत्, अस्माकं प्राथमिकस्तरे पुस्तकानि अपि कीदृशानि भवेन् इत्यादि विषये अत्र लिखितमस्ति। यः कोऽपि संस्कृतं पाठयति सः सरलमानकसंस्कृतस्य प्रयोगं करोतु इति सः तत्र वदति। सरल अर्थात् सिम्पल्, मानक अर्थात् स्टाण्डर्ड्, पुनश्च संस्कृत इत्युक्ते संस्कृत इति अस्ति। अतः SSC इति शब्दस्य अर्थं भवति अत्र सिम्पल् संस्कृत इति। अग्रिमप्रश्नः, का आपस्तु बुद्धिदात्री? आपस्तु इत्युक्ते किं भवति प्रारम्भिकसमये जानीमः। का आपस्तु बुद्धिदात्री इति प्रश्नः अस्ति। विलासस्य समुचितशिक्षा मित्रमण्डले एतासु न कापि इति। उत्तरं ये जानन्ति वक्तुम् अर्हन्ति। आपस्तु अर्थात् समस्या मध्ये, समस्याकाले समुचितशिक्षा एव
बुद्धिदात्री भवति। अग्रिमं प्रश्नं प्रति गच्छामः। यदि कक्षायां कश्चित् छात्रः उत्तरं वक्तुं समर्थो न भवति तदा अध्यापकः किं कुर्यात्? स्वयम् उत्तरेत्, छात्रस्य शारीरिकदण्डं स्यात्, छात्रस्य अनुत्तरं कारणं ज्ञातुं यत्नं करोति, अथवा अन्यान् छात्रान् उत्तरयितुम् आदिशेत्। अतः सम्यक् उत्तरम् अत्र भवति छात्रस्य अनुत्तरस्य कारणं ज्ञातुं प्रयत्नं करोति। पूर्वमपि एतत् प्रश्नम् अत्र स्थापितवान् आसन्। शिक्षायाः प्रमुखः अङ्गः के? अस्माकं शिक्षायाः प्रमुखः अङ्गः कः भवति? पाठ्यक्रमः, शिक्षकः, विद्यार्थी सर्वे। शिक्षायाः प्रमुखः अङ्गः भवति एते सर्वे एव। यदि एते सर्वे एतेषु एकः अपि न भवति चेत् अस्माकम् अङ्गः न भवितुम् अर्हति, शिक्षा भवितुं न अर्हति। शिक्षकः न भवति चेत् शिक्षादानं कथं भविष्यति? पाठ्यक्रमः नास्ति चेत् शिक्षकः केन पाठयिष्यति? विद्यार्थी नास्ति चेत् शिक्षकः कान् पाठयिष्यति? अतः अत्र सम्यक् उत्तरं भवति सर्वे। एते सर्वे एव किं भवन्ति? एकं क्षणं, प्रमुखः अङ्गः एते सर्वे एव भवन्ति। अग्रिमं प्रश्नं प्रति गच्छामः। आगमनविधेः प्रयोगः भवति कुत्र? भाषाशिक्षणे वा इतिहासशिक्षणे वा व्याकरणशिक्षणे वा काव्यशिक्षणे? समुचितविकल्पं ये जानन्ति वक्तुम् अर्हन्ति। आगमनविधेः प्रयोगः भवति व्याकरणशिक्षणे। आगमन एका पद्धतिः अस्ति, पुनश्च अन्य एका पद्धतिः भवति आगमनविधिः अर्थात् आरोह पद्धति, निगमनविधिः अर्थात् अवरोह पद्धति। यतोहि प्रयोगः व्याकरणशिक्षणे एव भवति। भवतः मते शिक्षायाः कस्य क्षेत्रस्य समस्या सर्वत्र महत्त्वपूर्णा? प्राथमिकक्षेत्रस्य, उच्चमाध्यमिक, माध्यमिक, तकनीकी। तकनीकी इत्युक्ते टेक्नोलॉजी। उत्तरं ये जानन्ति वक्तुम् अर्हन्ति। सरलः प्रश्नः एव अस्ति। प्राथमिकक्षेत्रस्य शिक्षा या यदि सम्यक् न भवति तर्हि बहु समस्या भवितुम् अर्हति। यतोहि प्राथमिकस्तरे यदि छात्रस्य उत्तमं न भवति, अनन्तरं सः अग्रे अपि तथा समर्थः न भवति ज्ञानं ग्रहीतुम्। अतः अत्र सम्यक् विकल्पः भवति प्राथमिकशिक्षा इति। अद्य एव एते केचन अत्यन्त सरलाः पुनश्च किञ्चित् कठिनाः प्रश्नाः आसन् केचन। वयं पुनः मिलामः अग्रिमदिवसे, पुनश्च अद्य सायंकाले अपि मिलामः। तत्र NCF अर्थात् नेशनल करिकुलम फ्रेमवर्क 2005 विषये चर्चां कुर्मः। पूर्वं 3 अपि भर्तृहरिविषये अपि वयं चर्चां कृतवन्तः। पुनः अपि मिलामः सायंकाले। तावत्पर्यन्तं विरमामि। जयतु भारतं, वदतु संस्कृतं। के कियत् अङ्कान् अपि आनीतवन्तः अपि कमेण्ट् बाक्स् मध्ये अपि लिखन्तु। धन्यवादः।